दिशां च पतये नमो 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 वृक्षेभ्यो हरिकेशेभ्यो पशूनां पतये नमो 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 नमः सस्कञ्जराय त्रिषेमते पतयेनां पतये नमो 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 बभ्रुषाय व्याधिनो व्याधिनां पतये नमो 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 हरिकेशाय पवीते पुष्पाणां पतये नमो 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 भवस्य हेत्ये जगतां पतये नमो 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 रुद्राय तदाविने क्षेत्राणां पतये नमो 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 नमः सूर्याय हत्याय बलानां पतये नमो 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 रोहिताय स्थपतये वृक्षाणां पतये नमो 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 मन्त्रणे वाणिजाय कक्षाणां पतये नमो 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 भुवन्तये वारिवस्कृतये औषधीनां पतये नमो नमो नमः उच्छैर्घोषाय कृदन्तये भक्तीनां पतये नमो नमः नमो नमो नमः कृत्सविता यथावते सत्त्वानां पतये नमो नमो नमः इति द्वितीयो नवाकः हरः वां नमः ॐ ज्येष्ठं च माधिपत्यं च मे मन्यष्टमे भामष्टमे मेमष्टमे म्भष्टमे जयमा च मे मेम्भष्टमे जयमा च मे महिमा च मे वरिमा च मे प्रतिभा च मे वर्ष्मा च मे द्राघुया च मरुद्धं च मरुद्धिष्टमे सत्यं च मे श्रद्धा च मे जगच्छ मे धनं च मे वशष्टमे त्रिशिष्टमे क्रीडा च मे मोदष्टमे जातं च मे जनिष्यमाणं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मरुद्धं च मरुद्धिष्टमे क्लप्तं च मे क्लप्तिष्टमे मतिष्टमे सुमतिष्टमे इति द्वितीयो नवाकः हरः ॐ नमो भगवते